આપ તમામને મારા નમસ્કાર। શ્રી ભરતપુર પ્રાથમિક શાળા, તાલુકો ભાણવડ, જિલ્લો દેવભૂમિ દ્વારકા। શાળામાં અભ્યાસ કરતી વિદ્યાર્થીની ખરા ડિમ્પલ કે જેઓએ માત્ર 10 જ દિવસની અંદર સરકારશ્રી દ્વારા બાળકોમાં સારા સંસ્કાર મળે તે હેતુથી શ્રીમદ ભગવદ્ ગીતાના અમુક શ્લોકો જે આપવામાં આવ્યા છે, તો આ દીકરીએ માત્ર 10 દિવસની અંદર જ તેઓને કંઠસ્થ કરેલ છે। તો ચાલો ડિમ્પલના મુખે જ આપણે એ શ્લોકોનું શ્રવણ કરીએ અને આપણા કર્ણને પવિત્ર કરીએ। ડિમ્પલબેન। धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सव मामका पाण्डवाश्चैव किम कुर्वत सञ्जय। नमोऽस्तु ते व्यासरसालभुत्ते फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्ण प्रज्वालितो ज्ञानमय प्रदीप। न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगे जीवितेन वा। सर्वोपनिषदो गावो दुग्धा गोपालनन्दन पार्थो वत्स सुधीर्भोक्ता दुग्धं गीतामृतं मह। गीता सुगीता कर्तव्या किमन्ये शास्त्रविस्तरे या स्वयं पद्मनाभस्य मुखं पद्मादिनिशता। असंशयं महाबाहो मनो दुर्निग्रहं च अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते। तानि सर्वाणि संयम्य युक्त आसीत् मत्पर वसेहि यस्य इन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनः तत्त्वदर्शिनः। उद्धरेदात्म आत्मानम् आत्मानम् असाधयेत् आत्मैव यात्मनो बन्धु रत्नैव रिपुरात्मनो। श्रद्धावान् लभते ज्ञानं तत्पर संयतेन्द्रिय ज्ञानं लब्ध्वा परां शान्ति मचिरेणाधिगच्छति। अग्नश्च श्रद्धानश्च संशयात्मा विनश्यति नायं लोकस्ति न परो न सुखं संशयात्मन। यद्यद् आचरति श्रेष्ठ तत्तदेव इतरो जनः स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते। सर्वभूतस्थात्मानं सर्वभूतानि चात्मनि ईश्वते योगयुक्तात्मा सर्वत्र समदर्शन। यो मां पश्यति सर्वत्र सर्व च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति। आत्मौपम्येन सर्वत्र सर्व च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति। युक्त आहारविहारस्य युक्तचेष्टस्तकर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। यज्ञशिष्टासिनः सन्तो मुच्यते स्वर्गिलिवशे उच्यते त्वङ्गं पापाय ये पचत्यात्मकारणा। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रिय सर्वभूतात्मभूतात्मा कुर्वन् अपि न लिप्यते। योगस्थ कुरुकर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्धसिद्धियो समो भूत्वा समत्वं योग उच्यते। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्म फलहेतुर्भूः मा ते सङ्गोष्ठकर्मणि। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदा आगमामायिनो नित्या तौ तिथिस्तत्त्वभारत। यं हि न यथतन्ते ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं षोडमृत्वा च कल्पते। सन्तुष्टः सततं योगी यतात्मा दृढनिश्चय मय्यर्पितय मनोबुद्धि यो मद्भक्तः समे प्रिय। सुखदुःखे समे कृत्वा लाभालाभो जयाजय ततो युद्धाय युज्यस्व नैवं पापं वापस्यसि। समः शत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गः विवर्जितः। अस्तु।